नमस्ते मित्राणि, अहं रूपेशः, मया साकम् अस्ति सूर्यनारायण आचार्यः। आवामस्वः सम्प्रति बरगडमण्डलस्य विश्वप्रसिद्ध धनुयात्रायां पश्यन्तु, बहवः जनाः सन्ति, बहु आनन्दमयाति। जनसमुद्र अस्ति अत्र मम भ्राता अपि अस्ति, विदेशः। आनन्दमयाति। आगच्छन्तु। तत्र अस्ति रामतुल्याम् उपविशामः। किं भवान् पुरीतः अस्ति वा? कथं लगति अनुभवः? अत्र ओडिशायां विश्वप्रसिद्ध धनुयात्रा बरगड मण्डले चलति। अत्र भगवतः श्रीकृष्णस्य सम्पूर्णकथाचरित चलति। तर्हि रङ्गमञ्चे प्रचलनं भवति। तर्हि आगच्छन्तु, पश्यामः अग्रे किमस्ति। अस्तु। गजराजः अस्ति। गच्छतु, पुनर्मिलामः। गजराजः आगच्छति। राजा सिंहासनावर उपविष्ट देव त्रिभुवन विजयी महाराजा कंस। अरे आशंका नमः मित्रेभ्यः। सम्प्रति अहम् अस्मि ओडिशाप्रदेशस्य बरगडमण्डले। अत्र विश्वप्रसिद्ध धनुयात्रा चलति। पश्यन्तु, मञ्चोपरि कंसमहाराजः अस्ति एवं अन्यतम विश्वप्रसिद्ध अस्य यात्रायां बहु आनन्दमस्ति एवं अत्र भगवतः श्रीकृष्णस्य सम्पूर्ण विषय सम्पूर्ण कथा चलति एवं पश्यन्तु, बहु आनन्देन चलति। अस्तु, नमो नमः।